न्यायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। आदित एव पठामः। वयं यत्पर्यन्तं दृष्टवन्तः अन्तिमवर्गे स्त्रीपुंसाभ्यां नैश्रयं भवनात् तदा भवति खलु पूर्णं प्रतिपादितं आम् मया तत्र तदा भवति अपत्याधिकारप्रकरणं चलति तत्र आचार्यः एकं ज्ञापकमपि तत्र उक्तवान् किं तत्र तेन तुल्यं क्रिया चेद्वति। वत्यर्थे तत्र किं न भवति नञ्प्रत्ययः वा नञ्प्रत्ययः न भवति इत्यपि आचार्यः उक्तवान् तत्र स्त्रीपुंवच्च इति तस्य कृते आचार्यः ज्ञापकमपि उक्तवान् तत्र पुंवत् इति प्रयोगः तत्र पुंवत् प्रयोगात् किम् अवगन्तव्यं वत्यर्थे अयं प्रत्ययः नास्ति कः प्रत्ययः नास्ति यदा स्नञ्प्रत्ययः वा स्नञ्प्रत्ययः वा न भवति इति आचार्यः तत् उक्त्वा वयम् अग्रे गच्छामः द्विगोः लुक अनपत्ये इति अस्ति द्विगोः लुक अनपत्ये इति अग्रिमं सूत्रम् अत्र लुक् विधायकं लुक् लोपविधा कुत्रचित् इदानीम् अग्रे द्वित्रिसूत्राणि एवम् अग्रे भवन्ति कानिचन सूत्राणि लुक् लोपविधायक सूत्राणि भवन्ति कुत्रचित् तत्र प्रत्ययानां तद्धितप्रत्ययानां लुक् लोपविधायक सूत्राणि सन्ति तेन कारणेन तत्र किञ्चित् दीर्घविवरणम् अपेक्षितं भवति अर्थात् केन तत्र प्रत्ययः भवति तदनन्तरं कथं तस्य लुक् लोपः इति किञ्चिदस्ति तत्र विवरणं वयं प्रयत्नं कुर्मः तत्र द्विगोः लुक् अनपत्ये इति त्रिपदं सूत्रं द्विगोः लुक् अनपत्ये इति त्रिपदं सूत्रम् अनुवृत्तिः अस्ति प्राग्दिव्यतः इति अनुवर्तते ज्ञाप्रातिपदिकादि तत्सर्वम् अधिकारः अस्ति भवन्तः जानन्ति प्रत्ययः इति अधिकारः अस्ति तर्हि तत्र एवमस्ति सूत्रार्थं पश्यामः द्विगोः निमित्तं यः तद्धितः अजादिः अनपत्यार्थः अपत्येतरार्थः अनपत्यार्थः अनपत्यं नाम साहित्ये अपत्याभावः इति अनपत्यमस्ति व्याकरणशास्त्रे अनपत्यमिति नास्ति तत्र अनपत्यता इत्युक्ते अपत्यार्थ इतर इत्यर्थः अनपत्य इति अपत्यार्थं विहाय इति अनपत्यार्थः प्राग्दिव्यतीयः तस्य लुक् स्यात् प्राग्दिव्यतीयः प्रत्ययः तस्य लुक् स्यात् प्राग्दिव्यतीयः कः प्राग्दिव्यतीयः प्रत्ययः तस्य लुक् भवति अर्थात् प्राग्दिव्यतीय तद्धित प्रत्ययस्य किं भवति लुक् भवति यत्र द्विगोः निमित्तं यः तद्धितः वयं जानीमः समासप्रकरणं पठितवन्तः ते जानन्ति तत्र तद्धितार्थ उत्तरपदसमाहारे च इति एकं सूत्रमस्ति तद्धितार्थ उत्तरपदसमाहारे च इति सूत्रेण यत्र समासः भवति सः वस्तुतः द्विगोः तत्र निमित्तमस्ति तादृशतद्धितः तत्र अनन्तरं पुनः अजादि अनपत्यार्थः प्राग्दिव्यतीयः अर्थात् अजादि प्रत्ययः यदि परे भवति तदपि कीदृशः अनपत्यार्थः अनपत्यार्थः इत्युक्ते अपत्य इतर अर्थकः प्राग्दिव्यतीयः प्रत्ययः यदि भवति तर्हि तस्य किं भवति इत्युक्तं लुक् भवति इति उक्तं तत्र तद् वस्तुतः यदा वयं सूत्रार्थं पश्यामः तद् कथं कनेक्ट् करणीयम् इति किञ्चित् कष्टं भवति तेन वयम् एवं कुर्मः तद् उदाहरणं पश्यामः उदाहरणेन तद् पूर्णं वयम् अवगन्तुं शक्नुमः सामान्यतः सूत्रस्य अर्थः एवमस्ति
द्विगुसंबंधी अजादि एवं अपत्यार्थ भिन्न तद्धित प्रत्ययस्य किं भवति प्राग्दिव्यतीयेषु अर्थेषु अपत्यार्थ भिन्न प्राग्दिव्यतीयेषु अर्थेषु तत्र किं भवति तद्धित प्रत्ययस्य लुक् लोपः भवति इति तस्य आशयः इति सामान्यतः आशयः। तर्हि यदा उक्तनिमित्तानि वयम् उदाहरणद्वारा वयं पश्यामः। उदाहरणे तत् कथं दृश्यते इति। उदाहरणं दत्तमस्ति पञ्चकपालः इति उदाहरणमस्ति। पञ्चकपालः इति उदाहरणम्। एतत्तु मीमांसा सम्बन्धी कश्चन शब्दविशेषः, यज्ञसम्बन्धी कश्चन शब्दविशेषः, पञ्चकपालेषु निर्वृत्तं पुरोडाशः इत्यादि यदा मीमांसा ग्रन्थेषु प्रसिद्धः शब्दः। तत्र केषुचित् यागेषु पञ्चसु कपालेषु तत्र एतत् करणीयं भवति। पुरोडाशः इत्युच्यते। पुरोडाशः इत्युक्ते यज्ञद्रव्यमस्ति। यज्ञद्रव्यमस्ति कश्चन यज्ञद्रव्यविशेषः। तर्हि पञ्चसु कपालेषु संस्कृतः पुरोडाशः इत्यर्थे पञ्चकपालः इति शब्दः। एकवारं पुनः पश्यतु। पञ्चसु कपालेषु संस्कृतः पुरोडाशः इत्यर्थः। अद्यापि काचित् नेट्वर्क् समस्या अस्ति मम। एकवारम् एकनिमेषं भवन्तः तदनीं पश्यन्तु। अस्तु, कनेक्ट् अस्ति। श्रूयते न? आम्। प्रातःकालतः काचित् समस्या अस्ति किञ्चित्। एनिवे अहम् आगच्छामि। एकनिमेषः। मम स्क्रीन् गतम्। एकनिमेषः। अस्तु, अहं स्क्रीन् आनयामि, चिन्ता नास्ति। तद् इदानीं सद्यः तु तावत् आवश्यकं नास्ति। तत्र एवमस्ति। पञ्चसु कपालेषु इति पञ्चन् इति शब्दः सुप् प्रत्ययः। कपाल इति शब्दः सुप् प्रत्ययः। पञ्चसु कपालेषु इत्युक्ते तत्र समासः भवति तद्धितार्थ उत्तरपद समाहारे च इति सूत्रेण तत्र समासः भवति। समासविषये तु अहम् इदानीं विवरणं कर्तुं न शक्नोमि। स विषयः अतीतः। तेन कारणेन अहं केवलम् उक्त्वा गच्छामि। पञ्चकपाल इति शब्दस्य निष्पत्तिः भवति। पञ्चकपाल। तर्हि पञ्चकपाल इति भवति चेत् पुनः पञ्चकपालेषु इत्यर्थे पञ्च पुनः तत्र किं भवति संस्कृतं भक्षाः इति एकं सूत्रमस्ति। किं सूत्रं? संस्कृतं भक्षाः इति एकं सूत्रमस्ति। तेन सूत्रेण तत्र अण् प्रत्ययः भवति। किं भवति? अण् प्रत्ययः भवति। संस्कृतं भक्षाः इति तद्धित एतदस्ति। तद्धित प्रत्ययः अण् प्रत्ययः भवति। संस्कृतं भक्षाः इति सूत्रं वयम् अग्रे पठामः। आचार्यः अत्र किञ्चित् लुक् विधायककार्याणि प्रथमं कृतवान्। वस्तुतः यदा लघुसिद्धान्तकौमुदीं वयं पश्यामः तत्र क्रमः एवं नास्ति। तेन कारणेन कानिचन सूत्राणि इतोपि वयम् अग्रे पठामः। इदानीं केवलं शृण्वन्तु। संस्कृतं भक्षाः इति एकं सूत्रं। तं सूत्रम् अहम् अग्रे पाठयामि। तत्र तेन सूत्रेण अण् इति प्रत्ययः अत्र विधीयते। तर्हि अण् प्रत्ययः भवति। तत् किं भवति? तत्र किमस्ति? द्विगुसमासः अस्ति। तद्धितार्थः अस्ति। संस्कृतार्थं संस्कृतं भक्षाः इति तत्र अप्रत्ययः आगतः। तर्हि तत्र संख्यापूर्वो द्विगुः इति तत्र द्विगुसंज्ञा अस्ति। अनन्तरं पुनः द्विगुसंज्ञा अस्ति इति कृत्वा अत्र इदानीं वयं सूत्रं पश्यामः अस्माकं
दिगोः निमित्तम् अस्ति तत्र, अर्थात् दिगोः निमित्तत्वम् अस्ति तत्र, अर्थात् दिगुसंज्ञा अस्ति तत्र। अनन्तरं तत्र अण् प्रत्ययः अस्ति, अण् प्रत्ययः अजादि अस्ति। पश्यतु, एकैकं निमित्तं पश्यामः सूत्रे। दिगोर्निमित्तं, दिगुनिमित्तत्वम् अस्ति, अत्र दिगुसंज्ञा अस्ति। अनन्तरम् अपरं तु अजादि प्रत्ययः, अण् इति प्रत्ययः, नकारः अण् इति प्रत्ययः अजादि प्रत्ययः अस्ति। तृतीयः विषयः अनपत्यार्थः, अत्र अपत्यार्थता नास्ति। अत्र किं कः अर्थः अस्ति? पञ्चसु कपालेषु संस्कृतः पूर्वडाशः इति अस्ति, संस्कृतं पक्षाः इति संस्कृतार्थे अण् प्रत्ययः, तर्हि तत्र अनपत्यार्थः। सो सर्वनिमित्तानि अत्र सन्ति। किं किमस्ति? दिगुनिमित्तत्वम्, अनन्तरम् अनपत्यार्थः, अनन्तरं प्राग्दिव्यदीय प्रत्ययः, अनन्तरं तद्धित प्रत्ययः। एतत् सर्वम् इति अजादि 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 प्रत्ययः। एतत् सर्वम् कपाल अण् इत्यत्र। तर्हि अनेन सूत्रेण किं भवति? दिगोः लुक् अनपत्ये इति अनेन सूत्रेण तत्र किं भवति? अण् इति प्रत्ययस्य तद्धित प्रत्ययस्य लुक् लोपः भवति। लुक् लोपः भवति चेत् पञ्चकपाल इत्येव भवति। यदि लुक् लोपः न भवति स्म तर्हि किं भवति स्म? तत्र आदिः भवति स्म इति भेदः। पाञ्चकपाल इति भवति स्म, अत्र पाञ्चकपाल इति न भवति, पञ्चकपाल इत्येव भवति। तद्धितरूपं भवति। तत्र अण् प्रत्ययस्य लुक् लोपः भवति। अण् प्रत्ययस्य लुक् लोपः भवति चेत् स्वाभाविकं तत्र अन्य तद्धित प्रत्यय सम्बन्धी अन्य कार्याणि अपि न भवन्ति, यथा आदिवृद्धि इत्यादि किमपि न भवति। तर्हि तत्र पञ्चकपाल इत्येव प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः प्रथमा एकवचने, सुप्रत्यये ऋत्वे विसर्गे पञ्चकपालः इति रूपं भवति। तत्र इति रूपसिद्धि। पञ्चकपाल इति पञ्चकपाल शब्दः, पञ्चकपाल शब्दस्य सामासिकं विवरणं मया प्रतिपादितं। पञ्चकपाल शब्दात् अनन्तरं पुनः संस्कृतं भक्षाः इति सूत्रेण अण् प्रत्ययः, तस्य अण् प्रत्ययस्य तद्धित प्रत्ययः, तस्य अण् प्रत्ययस्य दिगोः लुकनपत्ये इति सूत्रेण लुक् लोपः भवति। तर्हि पञ्चकपाल इत्यर्थः। पञ्चकपाल प्रथमा एकवचने पञ्चकपालः। दलप्रयोजनं प्रतिपादयति। तत्र प्रथमं दलमस्ति द्विगोः निमित्तम् इति किम्? द्विगोः निमित्तम् इति तत्र किमर्थं? यत्र दिगुसंज्ञा भवति तत्रैव अयं नियमः भवति। यत्र द्विगुत्वं नास्ति तत्र तु एतत् नास्ति। तत्र पाञ्चकपालम् इति शब्दः अस्ति। पाञ्चकपालम् इति, पाञ्चकपालम् इति तस्य प्रत्युदाहरणं। पाञ्चकपालम् इत्यस्य कः अर्थः? पाञ्चकपालम् इत्यस्य तत्रैव अर्थः दत्तः। पञ्चकपालस्य इदं खण्डम् इति पाञ्चकपालम् इति अस्ति। तत्र पञ्चकपालस्य इदं खण्डं, विवक्षा कथमस्ति? खण्डम् इति विवक्षा अस्ति। तत्र संख्या महत्वं, संख्या गौणः। यत्र संख्या मुख्यतया भवति तत्र द्विगुसमासः भवति। अस्मिन् पदे संख्या गौणमस्ति। अत्र कः अर्थः विवक्षितः अस्ति? खण्डम् इति विवक्षा अस्ति। पञ्चकपालस्य पुरोडाशः, पञ्चकपालः इत्युक्ते पुरोडाशः, पुरोडाशस्य खण्डम्, एक टुकड़ा। तर्हि पञ्चकपालस्य इदं खण्डम् इत्यर्थे तत्र द्विगुनिमित्तत्वं नास्ति, तत्र द्विगुसंज्ञा नास्ति। तत्र किमस्तं? तत्र विवक्षायां संख्या विवक्षा नास्ति, तत्र तु खण्डस्य विवक्षा अस्ति। तेन कारणेन तत्र द्विगुसंज्ञा नास्ति, द्विगुत्वं नास्ति, द्विगुनिमित्तत्वं नास्ति। तर्हि तादृशस्थाने एषः लुक्लोपः न भवति, तस्य लुक्लोपः न भवेत्। तदर्थम् अन्यस्थानेषु यत्र द्विगुनिमित्तत्वं नास्ति तादृशस्थानेषु लुक्लोपः न भवेत् इति निमित्तम् आचार्यः अत्र द्विगोर्निमित्तम् इति शब्दस्य प्रयोगं कृतवान्। यदि सूत्रे अयं शब्दः यदि नास्ति
तर्हि एतादृश अन्य सर्वस्थानेषु अपि अण् प्रत्ययस्य लुक् लोपः भवति स्म तन्मा भवतु इति कृत्वा दिगोः निमित्तं तेन पञ्चकपालस्य इदं खण्डम् इत्यत्र किं नास्ति तत्र लुक् लोपः नास्ति तस्य लुक् लोपः नास्ति किमर्थं लुक् लोपः नास्ति तत्र दिगुनिमित्तत्वं नास्ति इति कृत्वा तेन कारणेन आचार्यः सूत्रे दिगुनिमित्तत्वम् इति शब्दं तत्र स्थापितवान् तेन किं भवति तत्र पञ्चकपालस्य इदं खण्डम् इत्यत्र तत्र किं न भवति तत्र तस्य इदम् इति सूत्रेण तस्य इदम् इति सूत्रेण अण् प्रत्ययः भवति तत्र पञ्चकपाल शब्दः पञ्चकपाल शब्दात् विवक्षा अस्ति पञ्चकपालस्य इदम् इति विवक्षा सो पञ्चकपालस्य इदम् इत्यर्थे तत्र अग्रे एकं सूत्रं वयं पठामः तस्य इदम् इति तस्य इदम् इति सूत्रेण तत्र अण् प्रत्ययः भवति पूर्वतरसूत्रे संस्कृतं भक्षाः इति अण् प्रत्ययः आसीत् अत्र तु तस्य इदम् इति सूत्रेण अण् प्रत्ययः भवति तर्हि पञ्चकपाल अण् पञ्चकपाल अण् अत्र विवक्षा खण्डस्य विवक्षा अस्ति सांख्यिकी विवक्षा अत्र नास्ति तेन कारणेन अत्र द्विगुसंज्ञा विषयः नास्ति द्विगुसंज्ञा विषयः नास्ति इति कृत्वा अत्र अण् प्रत्ययस्य लोपः न भवति लुक् लोपः न भवति तेन किं भवति पञ्चकपाल अ पञ्चकपाल अ नकारस्य लोपः भवति संज्ञा लोपः पञ्चकपाल अ नित् अस्ति इति कृत्वा तद्धितेष्वचामादेः इति आदिवृद्धि आदिवृद्धि भवति चेत् पाञ्चकपाल इति भवति भवन्तः कृपया यदा भवतां पुस्तकं वा किमपि अस्ति नोट् कृत्वा गच्छन्तु तर्हि द्रष्टुं सरलं भवति पाञ्चकपाल इति भवति सो पञ्चकपाल प्लस् अण् अण् विधायकसूत्रं तस्य इदं तर अण् प्रत्ययः नकारः इत् पञ्चकपाल अ आदिवृद्धि पाञ्चकपाल अ यसेति च इति अकारलोपः पाञ्चकपाल अ पाञ्चकपाल सुप्रत्यये नपुंसकलिङ्गस्य विवक्षा अस्ति नपुंसकलिङ्गे किं भवति तत्र अमादेशः पूर्वरूपं तत्र पाञ्चकपालम् इति रूपं भवति रैट् अग्रे गच्छामः अग्रिमं रूपमस्ति अग्रिमं तत्र दलप्रयोजनमस्ति अजादिः किम् इति दलप्रयोजनम् अजादिः किम् अजादिप्रत्ययः इति किमर्थम् उक्तमस्ति तत्र तत् स्पष्टम् हलादिप्रत्ययः भवति चेत् तत्र लुक् लोपः न भवति अजादिप्रत्यये परे भवति स्वरादि भवति चेत् भवति यत्र यत्र किं भवति अन्य सर्वनिमित्तमस्ति परन्तु प्रत्ययः तु अग्रे हलादि अस्ति चेत् तत्र लुक् लोपः न भवति तस्यापि एवम् उक्तं पश्यतु पञ्चगर्गरूप्यम् इति उदाहरणं पञ्चगर्गरूप्यम् इति किमस्ति पञ्चगर्गरूप्यम् पञ्चभ्यः गर्गेभ्यः आगतम् इति अस्ति पञ्चभ्यः गर्गेभ्यः आगतम् इत्यर्थे पञ्चभ्यः गर्गेभ्यः आगतम् पश्यतु अत्र पञ्चभ्यः गर्गेभ्यः आगतम् इत्यर्थे हेतुमनुष्येभ्यः इति रूप्यप्रत्ययः अस्ति अत्र कः प्रत्ययः रूप्यप्रत्ययः एतद् ह्यः अपि वयं रूप्यप्रत्ययविषये वयं श्रुतवन्तः अद्यापि स एव प्रत्ययः हेतुमनुष्येभ्यः रूप्यप्रत्ययः तत्र तद्धितार्थः इति द्विगुसमास
मम अद्य कदाचित् एवं बहु समस्या अस्ति न जानामि। एकनिमेषः अहम् एकनिमेषं तिष्ठतु। अहं किञ्चित् मम इंटरनेट कनेक्शन किञ्चित् परिवर्तनं कर्तुं प्रयत्नं करोमि। तर्हि किञ्चित् स्टेबल भवति वा इति पश्य। वयमेवं तर्हि अजादि इति तत्र हलादि अस्ति। पञ्चभ्यः गर्गेभ्यः इति अस्ति। तर्हि पञ्चगर्ग इति शब्दः, पञ्चगर्गशब्दात् रूप्य इति प्रत्ययः। तर्हि पञ्चगर्गरूप्यम् इति रूपं भवति। तत्र किं नास्ति, तत्र रूप्यप्रत्ययस्य लुक् लोपः न भवति। तत्र रूप्यप्रत्ययस्य लुक् लोपः न भवति। किमर्थं नास्ति इत्युक्ते तत्र हलादि प्रत्ययः अस्ति। रूप्य रूप्य इत्यत्र रेफेण आरम्भः, तत्र अजादित्वं नास्ति। तेन कारणेन तत्र तस्य लुक् लोपः न भवति। तर्हि एतादृशसन्दर्भे लुक् लोपः न भवेत्। यत्र हलादि तद्धितप्रत्ययः परे भवति तत्र लुक् लोपः न भवेत् इति कृत्वा आचार्यः सूत्रे कः शब्दः तत्र अजादि इति दलस्य प्रयोगं कृतवान् इति। अनपत्ये इति अपि अस्ति। अनपत्यार्थे इति किमर्थम्? अपत्य भिन्ने अर्थे। यत्र अपत्यार्थः भवति तत्रापि लुक् लोपः न भवेत्। अपत्य इतर अर्थेषु प्राग्दिव्यतीयेषु अर्थेषु तत्र अपत्य इतर इति इत्युक्ते यत्र अपत्यार्थः अस्ति तत्र अयं लुक् लोपः न। तदा पश्यतु, द्वयोः मित्रयोः अपत्यम्, द्वयोः मित्रयोः अपत्यम् इति द्वैमित्रिः इति प्रयोगः। द्वैमित्रिः इति द्वैमित्रिः द्वयोः मित्रयोः अपत्यम् इत्यर्थे किं भवति? द्विमित्रशब्दः मूलशब्दः। द्विमित्रशब्दात् किं भवति? अत इञ् इति एकं सूत्रम्। एतानि सर्वाणि सूत्राणि अपि अग्रे वयं पठामः। किञ्चित् इदानीं केवलं सूचनारूपेण वदामि। अत इञ् इति सूत्रेण इञ् प्रत्ययः भवति। द्विमित्र इञ्, द्विमित्र इञ्। तर्हि तत्र द्विमित्र इञ् इति ञकारः इत् भवति। तेन कारणेन तद्धितेष्वचामादेः इति आदिवृद्धि। सो इकारस्य वृद्धौ द्वैमित्र इ, द्वैमित्र इ, यस्य इति च इति अकारलोपः। द्वैमित्र इ, द्वैमित्रि सुप्रत्यये विसर्गे द्वैमित्रिः इति रूपं भवति। अर्थात् द्वयोः मित्रयोः अपत्यम् इत्यर्थे द्वैमित्रिः इति शब्दः। यदा सौमित्री, सुमित्रा इति सौमित्री इति भवति, एवं द्विमित्र इति द्वैमित्री इति भवति। एवं आदिवृत्तिम्। अग्रे इदानीं तत्र सर्वविध उदाहरणानि तस्य समाप्तानि इति मन्ये। वयम् अग्रिमं सूत्रं प्रति गच्छामः। गोत्रे अलुक् अजि इति सूत्रम्। गोत्रे अलुगजि। तत्र अत्र किमस्ति? लुक् न भवति इति प्रतिपादयति कुत्रचित्। गोत्रे अलुक् अचि इति त्रिपदं सूत्रं किमस्ति? गोत्रे अलुक् अचि इति त्रिपदं सूत्रं। तत्र प्राग्दिव्यतः इति अनुवर्तते अधिकारः, ज्ञाप्रातिपदिकात् इत्यपि अधिकारः, प्रत्ययः इत्यपि अधिकारः। तत्र किमस्ति? यत्र अजादि प्राग्दिव्यतीय किं भवति? तत्र अजादौ प्राग्दिव्यतीये विवक्षिते
यत्र प्राग्दीव्यतीय अर्थस्य विवक्षा अस्ति तत्र अजादौ अजादि प्रत्यये परे प्राग्दीव्यतीये अजादौ विवक्षिते गोत्र प्रत्ययस्य किं भवति अलुक् स्यात् गोत्र प्रत्ययस्य अलुक् स्यात् गोत्र प्रत्ययः गोत्रार्थेपि प्रत्ययः भवति तर्हि गोत्रार्थे यः प्रत्ययः भवेत् वर्तेत तस्य प्रत्ययस्य किं भवति लुक् भवितुमर्हति परन्तु अत्र अनेन सूत्रेण लुक् किं करोति लुक् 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 निषेधः क्रियते लुक् इत्यस्य अत्र निषेधः क्रियते एकवारं सूत्रार्थं पश्यतु अजादौ प्राग्दीव्यतीये विवक्षिते अर्थात् यत्र प्राग्दीव्यतीयस्य अर्थस्य विवक्षा भवति तत्र तादृशे अर्थे वर्तमानस्य अजादि प्रत्ययस्य किं भवति अजादौ प्रत्यये परे गोत्र प्रत्ययस्य अजादि गोत्र प्रत्ययस्य अजादौ प्रत्यये परे गोत्र प्रत्ययस्य अलुक् स्यात् इति अस्ति तत्र अहं पश्यामि गर्गाणां छात्रः इति तत्र वस्तुतः एक विग्रहवाक्यं दत्तमस्ति तद् अग्रे इदानीं एकसूत्रानन्तरं तत्र भवति तत्र गार्गीयाः इति एतस्य उदाहरणं भवति किञ्चित् अग्रिम आपत्यस्य च तद्धिते अनाति इति सूत्रं पश्यतु तदनन्तरम् अत्र गर्गीयाः टेक्स्ट् मध्ये दर्शयामि अत्र गर्गीयाः इति उदाहरणं पश्यतु गार्गीयाः इति उदाहरणं दृश्यते तस्य विग्रहवाक्यमस्ति गर्गाणां छात्राः इति गर्गाणां छात्राः इति गार्गीयाः इत्यस्य विग्रहवाक्यमस्ति वृद्धाच्छः इति एकसूत्रं स्मारयति आचार्यः तत्र वृद्धाद् तत्र तत्सूत्रं पुनः अग्रे पश्यामः वयं छप् प्रत्ययविधायकं सूत्रम् इति तत्र इदानीम् अवगच्छतु तत्र वृद्धसंज्ञा भवति यत्र वृद्धसंज्ञा भवति तत्र छप् प्रत्ययः भवति इति तद् वृद्धाच्छः इति सूत्रमपि वयम् अग्रे पठामः इदानीम् अहं विवरणं न करोमि केवलं जानन्तु छप् प्रत्ययविधायकं सूत्रमेतत् कं प्रत्ययं कस्य प्रत्ययस्य विधानं करोति छप् प्रत्ययस्य विधानं करोति इति जानन्तु तावदेव छप् प्रत्ययस्य वयं ह्यः अपि तं सूत्रं दृष्टवन्तः यत्र यत्र छप् प्रत्ययः भवति तत्र तस्य ईय आदेशः भवति आयनेयीनीयानां फटकचिकां प्रत्ययादीनाम् इति सूत्रं ह्यः अस्माभिः गणे स्थापितमस्ति भवन्तः तद् द्रष्टुं शक्नुवन्ति तत्र छप् प्रत्ययः यदि भवति छप् प्रत्ययस्य किं भवति छप् प्रत्ययस्य ईय इति आदेशः भवति छप् प्रत्ययस्य ईय इति आदेशः भवति तद् केवलम् इदानीं मनसि स्थापयतु अग्रिमम् उदाहरणमपि अग्रिमं सूत्रमपि वयं पठामः तदनन्तरं वयं पुनः पूर्णप्रक्रियां पश्यामः तर्हि इदानीम् उक्तसूत्रस्य अर्थः पुनरेकवारं गोत्रे अलुक् अचि इति त्रिपदं सूत्रं सूत्रार्थः अजादौ प्राग्दीव्यतीये विवक्षिते गोत्रप्रत्ययस्य अलुक् स्यात् इति सूत्रार्थः गर्गाणां छात्राः इति विग्रहवाक्यं कस्य शब्दस्य गार्गीयाः इति शब्दस्य विग्रहवाक्यं गर्गाणां छात्राः इति स्मरणार्थम् आचार्यः उक्तवान् वृद्धाच्छः इति सूत्रस्य छप् प्रत्ययविधायकं सूत्रम् एतत् छात्रगणः इत्यर्थे तत्र छात्राणां समूहः तत्र छात्रगणः इत्यर्थे तत्र छप् प्रत्ययः आगतः वृद्धाच्छः इति छप् प्रत्ययस्य किं भवति तत्र कारः अवशिष्यते तत्र ईय इति आदेशः भवति तत्र ईय आदेशः भवति इति एतावत् ज्ञात्वा अग्रे गच्छामः आपत्यस्य च तद्धिते अनाति इति तत्र किमस्ति आपत्यस्य च तद्धिते अनाति इति एकं सूत्रं तत्र किम् एकलोपविधायकं सूत्रमस्ति